ययातिरुवाच अतृप्तोऽस्म्यद्य कामानां ब्रह्मन् दुहितरिस्मते व्यत्ययस्तां यथा कामं वयशायोऽभिधास्यति इति लब्धव्यवस्थानः पुत्रं ज्येष्ठमवोचत यदोतात्प्रतीच्छेमां जरां देहि निजं वयः मातामहकृतां वत्स न तृप्तो विषयेऽहं वयसा भवदीयेन रंशे कतिपया समाः यदुरुवाच नोत्सहे जरसा स्थातुं मन्तरा प्राप्तया तव अविदित्वा सुखं ग्राम्यं वैतृष्ण्यं नेति पूरुषः तुर्वशुश्चोदितः पित्रा द्रुह्युश्चानुश्च भारत प्रत्याचक्षुर्धर्मज्ञा ह्यनित्ये नित्यबुद्धयः अपृच्छत्तनयं पूरुं वयसोनं गुणाधिकं न त्वमग्रजवद्वत्स मां प्रत्याख्यातुमर्हसि पुरुरुवाच को नु लोके मनुष्येन्द्र पितुरात्मकृतः पुमान् प्रतिकर्तुं क्षमो यस्य प्रसादाद्विन्दते परम् उत्तमश्चिन्तितं कुर्यात् प्रोक्तकारीनु मध्यमः अधमो श्रद्धया कुर्यात् कर्तोच्चरितं पितुः इति प्रमुदितः पूरुः प्रत्यगृह्णाज्जरां पितुः सोऽपि तद्वयसा कामान् यथा वज्जुजुषे नृपा सप्तद्वीपपतिः सम्यक् पितृवत् पालयन् प्रजाः यथोपजोषं विषयान् जुजुषे व्याहतेन्द्रियः देवयान्त्यनुदिनं मनोवाग्देहवस्तुभिः प्रेयसः परमां प्रीतिम् उवाह प्रेयसीरः अयजद्यज्ञपुरुषं चतुर्भिर्भूरि दक्षिणेः सर्वदेवमयं देवं सर्ववेदमयं हरिं यस्मिन्निदं विरचितं व्योम्नीव जलदावलिः नानेव भाति नाभाति स्वप्नमाया मनोरथः तमेव हृदि विन्यस्य वासुदेवं गुहाशयं नारायणमणीयासं निराशीरयजत्प्रभुम् एवं वर्षसहस्राणि मनः षष्ठैर्मनः सुखं विदधानोऽपि नातृप्यत् सार्वभौमः कदिन्द्रियैः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे अष्टादशोऽध्यायः। अथैकोनविंशोऽध्यायः। श्रीशुक उवाच स इत्थमाचरन् कामान् स्त्रैणोपह्नवमात्मनः बुद्ध्वा प्रियायै निर्विण्ण गाथामेतामगायत शृणु भार्गव्यमुमं गाथां मद्विधाचरितं भुवि धीरा यस्यानुशोचन्ते वने ग्रामनिवासिनः बस्त एको वने कश्चित् विचिन्वन्त्रियमात्मनः ददर्श कूपे पतितां स्वकर्मवशगामजां तस्या उद्धरणयोपायं बस्तः कामी विचिन्तयन् व्याधत्ततीर्थमुद्धृत्य विषाणाग्रेण रोधसी सौतिर्यकूपात् शुश्रोणि तमेव चकमे किल दयावृतं समुद्वीक्ष्य बह्वयोजाः कान्तकामिनिः पीवानामश्रुलं प्रेष्ठं मीढ्वाशं याभकोविदं स एको जवृषस्तासां बह्वीनां रतिवर्धनः रेमे कामग्रहग्रस्त आत्मानं नावबुध्यत तमेव प्रेष्ठतमया रममाणामजान्यया विलोक्य कूपसंविघ्ना नामिष्यद्वस्तकर्म तत् तं दुःहृदं सहद्रूपं कामिनं क्षणसौहृदम् इन्द्रियाराममुत्सृज्य स्वामिनं दुःखिता ययौ सोऽपि चानुगतस्त्रेणः कृपणस्तां प्रसादितुं कुर्वन्निडविडाकारं नाशक्नोत्पथि सन्धितुं तस्यास्तत्र द्विजः कश्चित् दजास्वाम्यच्छिनदृशा लम्बन्तं वृषणं भूयः सन्ददेर्थाय योगवेत् सम्बद्धवृषणः सोऽपि ह्यजया कूपलब्धया
कालं बहुतिथं भद्रे कौमेर्नाद्यापि तुष्यति तथाहं कृपणः शुभ्रो भवत्यः प्रेमयन्त्रितः आत्मानं नाभिजानामि मोहितस्तव मायया यत्पृथिव्यां व्रीहियवं हिरण्यं पशवः स्त्रियः न दुह्यन्ति मनः प्रीतिं पुंसः कामः तस्य ते न जातु कामः कामान् मुपभोगेन शाम्यति हविषा कृष्णवर्त्मेव भूय एवाभिवर्धते यदा न कुरुते भावं सर्वभूतेष्वमङ्गलं समदिष्टेस्तदा पुंसः सर्वा सुखमया दिशः या दुस्त्यजा दुर्मतिभिर्जीर्यतो या न जीर्यते तां तृष्णां दुःखनिवहां शर्म कामो धृतं त्यजेत् मात्रा स्रवस्त्रा दुहित्रा वा नाविविक्ता सनो भवेत् बलवानिन्द्रियागामो विद्वांसमपि कर्षति पूर्णं वर्षसहस्रं मे विषयान् सेवतो सकृत् तथापि चानुसवनं तृष्णा तेषूपजायते तस्माद्देतामहं त्यक्त्वा ब्रह्मण्याधाय मानसं निर्द्वन्द्वो निरहङ्कारश्चरिष्यामि मृगैः सह दृष्टं सुतमसद्बुद्ध्वा नानुध्यानेन संविशेत् संसृति चात्मनाशं च तत्र विद्वांस आत्मदृक् इत्युक्त्वा नाहुषो जायां तदीयं पूरवे पयः दत्त्वा स्वां जरसं तस्मात् आददे विगतस्पृह दिशि दक्षिणपूर्वस्यां द्रुह्युं दक्षिणतो यदुं प्रतीच्यां तुर्वसुं चक्र उदिच्यामनुमीश्वरं भूमण्डलस्य सर्वस्य पुरुर्महत्तमं विशाम् अभिषिच्याग्रजास्तस्य वशे स्थाप्य वनं ययौ आसेवितं वर्षपूगान् षड्वर्गं विषयेषु सः क्षणेन्मुमुचे नीडं जातपक्ष इव द्विजः स तत्र निर्मुक्तसमस्तसङ्ग आत्मानुभूत्या विधुतत्रिलिङ्गः परे मले ब्रह्मणि वासुदेवे लेभे गतिं भागवतीं प्रतीतः श्रुत्वा गाथं देवयानी मेने प्रस्तोभमात्मनः स्त्रीपुंसो स्नेहवैक्लव्यात् परिहासमिवेरितं सार्सन्निवासं सुहृदां प्रपायामिव गच्छतां विज्ञायेश्वरतन्त्राणां मायाविरचितं प्रभो सर्वत्र सङ्गमुत्सृज्य स्वप्नोपम्येन भार्गवे कृष्णे मनः समावेश्य यधुनो लिङ्गमात्मनः नमस्तुभ्यं भगवते वासुदेवाय वेधसे सर्वभूताधिवासाय शान्ताय बृहते नमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे एकोनविंशोऽध्यायः अथ विंशोऽध्यायः श्रीशुक उवाच पुरुर्वशं प्रवक्ष्यामि यत्र जातोऽसि भारत यत्र राजर्षयो वंश्या ब्रह्मवश्याश्च जज्ञिरे जन्मे जयो यभूत्पुरोः प्रचिन्वांस्तत्सुतस्ततः प्रवीरोऽथ नमश्चुर्वै तस्मच्चारूपदो भवत् तस्य सद्युरभूत्पुत्रस्तस्मात् बहुगवस्ततः संयातिस्तस्य हंयाति रौद्रा स्वस्तत्सुतः स्मृतः ऋतेयुस्तस्य कुक्षेयुः स्थण्डिलेयुः कृतेयुकः जलेयुः सन्ततेयुश्च धर्मसत्यव्रतेयवः दशैतेऽप्सरसः पुत्रा वनेयुश्चावमः स्मृतः हिताच्यामिन्द्रियाणीव मुख्यस्य जगदात्मनः ऋतेयोरन्ति भारोऽभूत् त्रयस्तस्यात्मजा नृप सुमतिर्ध्रुवो प्रतिरथः कण्वो प्रतिरथात्मजः तस्य मेधातिथिस्तस्मात् प्रस्कण्वाद्या द्विजातयः पुत्रो भूत्सुमतेरैभ्यो दुष्यन्तस्तत्सुतो मतः
दुष्यन्तो मृगयां यातः कण्वाश्रमपदं गतः तत्रासीनां स्वप्रभया मण्डयन्तीं रमामिव विलोक्य सद्यो मुमुहे देवमायामिव स्त्रियं बभासे तां वरारोहां भटैः कतिपयैर्धृतः तद्दर्शनप्रमुदितः सन्निवृत्तपरिश्रमः पप्रच्छकामसन्तप्तः प्रहसंस लक्षणया गिरा कां त्वं कमलपत्राक्षे कस्यासि हृदयङ्गमे किं वा चिकीर्षितं तत्र भवत्या निर्जने वने त्यक्तं राजन्यतनयां वेदम्यहं त्वां सुमध्यमे न हि चेतः पौरवाणाम धर्मे रमते क्वचित् शकुन्तलोवाच विश्वामित्रात्मजैवाहं त्यक्ता मेनकया वने वेदैतद्भगवान् कण्वो वीर किं करवामते आस्यतां ह्यरविन्दाक्ष गृह्यतामर्हणं च नः भुज्यतां सन्ति नीवारा उष्यतां यदि रोचते दुष्यन्त उवाच उपपन्नमिदं शुभ्रो जाता यः कुशिकान्वये स्वयं हि वृणते राज्ञां कन्यकः सदृशं वरम् औमुत्युक्ते यथा धर्मम् उपयेमे शकुन्तलां गान्धर्वविधिना राजा देशकालविधानवेत् अमोघवीर्यो राजर्षिम् अहिष्यां वीर्यमादधे शोभूते स्वपुरं यातः कालेन सूतसासुतं कण्वः कुमारस्य वने चक्रे समुचिताः क्रियाः बद्ध्वा मृगेन्द्रांस्तरसा क्रीडति स्म स बालकः तं दुरत्ययविक्रान्तम् आदाय प्रमदोत्तमा हरेरंशांस सम्भूतं भर्तुरन्तिकमागमत् यदा न जगृहे राजा भार्यापुत्रावनिन्दितौ शृण्वतां सर्वभूतानां खेवागाः शरीरिणी माता भस्त्रा पितुः पुत्रो येन जातः स एव सः भरस्वपुत्रं दुष्यन्तम् आवमस्थां शकुन्तलां रेतोधा पुत्रो नयति नरदेवयमक्षयात् त्वं चास्य धाता गर्भस्य सत्यमाह शकुन्तला पितर्युपरते सोऽपि चक्रवर्ती महायशाः महिमा गीयते तस्य हरेरंशभुवो भुवि चक्रं दक्षिणहस्तेश्य पद्मकोशस्य पादयोः ईजे महाभिषेकेण शोभिषिक्तोऽधिराड्विभुः पञ्चपञ्चाशतामेध्यैर्गङ्गायामुनवाजिभिः मामतेयं पुरोधाय यमुनायामनुप्रभुः अष्टसप्ततिमेध्यास्वान् बबन्ध प्रददद्वसु भरतस्य हि शोष्यन्ते अग्निः शाची गुणेचितः सहस्रं वद्वशो यस्मिन् ब्राह्मणागा विभेजिरे 33 ह्याश्वान् बद्ध्वा विस्मापयन् नृपान् दोष्यन्तिरत्यगान् मायां देवानं गुरुमाययौ मृगात् शुक्लदत्तः कृष्णान् हिरण्येन परिवृतान् अदात्कर्मणि मश्नारे नियुतानि 14 भरतस्य महत्कर्म न पूर्वे न परे नृपाः नैवापुर्नैव प्राप्स्यन्ते बाहुभ्यां त्रिदिवं यथा किरातहूणान् यवनान् नन्ध्रान् कङ्कान् खशाञ्चकान् अब्रह्मण्यान् नृपान् चाहन् म्लेच्छान् दिग्विजयेऽखिलान् जित्वा पुरासुरा देवान् ये रसौकांसि भेजिरे देवस्त्रियो रसां नीताः प्राणिभिः पुनराहरत् सर्वकामान् दुदुहतुः प्रजानं तस्य रोदसी समास्त्रिणवसाहस्रिर्दिक्षु चक्रमवर्तयत् स सम्राट् लोकपालाख्यम् ऐश्वर्यमधिराष्ट्रियं चक्रं चास्खलितं प्राणान् मिषेत्युपररामः तस्यासन्नृपवैदर्भ्यः पत्न्यस्तिस्रः सुसम्मताः
जघ्नुस्त्यागभयात् पुत्रान् नानुरूप इतीरिते तस्यैवं वितथे वंशे तदर्थं यजतः सुतं मरुतस्तोमेन मरुतो भरद्वाजम् उपाददुः अन्तरवत्न्यां भ्रातृपत्न्यां मैथुनाय बृहस्पतिः प्रवृत्तो वारितो गर्भं सप्त्वा वीर्यमवासृजत् तं त्यक्तु कामां ममतां भर्तृत्यागविशङ्कितां नाम निर्वचनं तस्य श्लोकमेनं सुरा जगुः मूढे भरद्वाजमिमं भरद्वाजं बृहस्पते यातो तदुक्त्वा पितरो भरद्वाजस्ततः स्वयं चोद्यमानासुरैरेवं मत्वा वितथमात्मजं व्यसृजन्मरुतो बिभ्रन् दत्तोऽयं वितथेन्वये इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे 20ोऽध्यायः। अथैकविंशोऽध्यायः। श्रीशुक उवाच वितथस्य सुतो मन्युर्बृहत्क्षत्रो जयस्ततः महावीर्यो नरो गर्गः संकृतिस्तु नरात्मजः गुरुश्चरन्ति देवश्च संकृतेः पाण्डुनन्दन रन्ति देवस्य हि यश इहामुत्र च गीयते वियद्वित्तस्य ददतो लब्धं लब्धं बुभुक्षतः निष्किञ्चस्य धीरस्य सकुटुम्बस्य सीदतः व्यतीयुरचष्ट चत्वारिंशदहन्यापि बतः किल घृतपायाससंयावं तोयं प्रातरुपस्थितं कृच्छ्रप्राप्तकुटुम्बस्य क्षुत्रिभ्यां जातवेपथोः अतिथिर्ब्राह्मणः काले भोक्तुकामस्य चागमत् तस्मै संव्यभजत्सोन्नं नमादृत्य श्रद्धयान्वितः हरिं सर्वत्र सम्पश्यन् स भुक्त्वा प्रययो द्विजः अथान्यो भोक्ष्यमाणस्य विभक्तस्य महीपते विभक्तं व्यभजत् तस्मै विशलाय हरिं स्मरन् याते शूद्रे तमन्योगाद् अतिथि स्वभिरावृतः राजन्मेदीयतामन्नं शगणाय बुभुक्षते स आदृत्यावशिष्टं यत् बहुमानपुरस्कृतं तच्च दत्त्वा नमश्चक्रे श्वभ्यः स्वपतये विभुः पानीयमात्रं मुच्छेषं तच्चैकः परितर्पणं पास्यतः पुल्कसौभ्यागात् अदपोदेय्यशुभस्य मे तस्य तां करुणां वाचं निशम्य विपुलश्रमां कृपया वृषतन्तप्त इदमाहामृतं वचः न कामयेऽहं गीतिमीश्वरात् पराम् अष्टर्धियोक्तामपुनर्भवं वा आर्तिं प्रपद्येऽखिलदेहभाजाम् अन्तः स्थितो ये न भवन्त्यदुःखाः क्षोत्रेश्रमो गात्रपरिश्रमश्च दैन्यं क्लमः शोकविषादमोहाः सर्वे निवृत्ताः कृपणस्य जन्तोर्जिजीविषोर्जीवजलार्पणान्मे इति प्रभास्य पानीयं म्रियमाणः पिपासया पुल्कसाया दधाधीरो निसर्गकरुणो नृपः तस्य त्रिभुवनाधीशः फलदः फलमिच्छताम् आत्मानं दर्शयाञ्चक्रुर्माया विष्णो विनिर्मिताः स वै तेभ्यो नमस्कृत्य निसङ्गो विगतस्पृह वासुदेवे भगवते भक्त्या चक्रे मनः परम् ईश्वरालम्बनं चित्तं कुर्वतो नन्यराधसः मायागुणमयी राजन् स्वप्नवत् प्रत्यलीयत तत्प्रसङ्गानुभावेन रन्ति देवानुवर्तिनः अभवन् योगिनः सर्वे नारायणपरायणाः
गर्गाचिनस्थितो गार्ग्यः क्षत्राद् ब्रह्मयवर्तत दुरितक्षयो महावीर्यात् तस्य त्रय्यारुणिः कवेः पुष्करारुणिरित्यत्र ये ब्रह्मण गतिं गताः बृहत्क्षत्रस्य पुत्रोऽभूत् धस्ते युद्धस्तिनापुरम् अजमीढो द्विमीढश्च पुरमीढश्च हस्तिनः अजमीढस्य वंश्याशुः प्रियमेधादयो द्विजाः अजमीढाद्बृहद्दिशुस्त तस्य पुत्रो बृहद्धनुः बृहत्कायस्ततस्तस्य पुत्र आसीज्जयद्रथः तत्सुतो विशदस्तस्य सेनजित्समजायत रुचिराश्वो दृढहनुः काश्यो वत्सश्च तत्सुताः रुचिराश्वसुतः पारः पृथुसेनस्तदात्मजः पारस्य तनयो नीपस्तस्य पुत्रशतं त्वभूत् सकृत्व्यां शुकन्यायां ब्रह्मदत्ममजीजनत् स योगी गविभार्यायां विश्वक्षेणमधात्सुतं जेगीषव्योपदेशेन योगतन्त्रं चकारः उदखन्नस्ततस्तस्मात् भल्लादोपार्हदीशवाः यविनरो द्विमीढस्य इतिमास्तत्सुतः स्मृतः नाम्ना सत्यधृतिर्यस्य दृढनेमिः सुपार्श्वकृत् सुपार्श्वात् सुमतिस्तस्य पुत्रः सन्नतिमांस्ततः कृतिर्हिरण्यनाभाद्यो योगं प्राप्य जगोस्मषट् संहितः प्राच्यसाम्नां वै नीपो ह्युग्रायुधस्ततः तस्य क्षेम्यः सुवीरोऽथ सुवीरस्य रिपुञ्जयः ततो बहुरथो नाम पुरमीढो प्रजोऽभवत् नलिन्यामजमीढस्य नीलः शान्तिः सुतस्ततः शान्तेषु शान्तिस्तत्पुत्रः पुरुजोर्कस्ततोऽभवत् भर्म्याश्वतनयस्तस्य पञ्चाशन्मुद्गलादयः यविनरो बृहद्दिशुः काम्पिल्यः सञ्जयः सुताः भर्म्याश्वः प्राह पुत्रा मे पञ्चानं रक्षणाय हि विषयाणामलिमे इति पञ्चालसंज्ञिताः मुद्गलाद् ब्रह्मनिर्वृत्तिं गोत्रं मोद्गल्यसंज्ञितं मिथुनं मुद्गलाद् भार्म्यात् दिवो दासः पुमानभूत् अहल्या कन्यका यस्यां शतानन्दस्तु गौतमात् तस्य सत्यधृतिः पुत्रो धनुर्वेदविशारदः शरद्वांस्तत्सुतो यस्मात् दुर्वशी दर्शनात् किल शरस्तम्बे पतत्रेतो मिथुनं तदद्भुच्छुभं तद्दृष्ट्वा कपयाद्गृह्णात् छन्तनुर्मृगयां चरन् कृपः कुमारः कन्या च द्रोणपत्न्यभवत्कृपे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे एकविंशोऽध्यायः। अथ द्वाविंशोऽध्यायः। श्रीशुक उवाच मित्रेयुश्च दिवो दासात् च्यवनस्तत्सुतो नृप सुदाशः सह देवोऽथ सोमको जन्तु जन्मकृत् तस्य पुत्रशतं तेषां यवीयान् कृशतः सुतः द्रुपदो द्रौपदी तस्य धृष्टद्युम्नादयः सुताः धृष्टद्युम्नाद्धृष्टकेतुर्भार्म्यः पञ्चालका इमे योजमीढसुतो ह्यन्य ऋक्षः संवर्णस्ततः तपत्यां सूर्यकन्यायां कुरुक्षेत्रपतिः कुरुः परीक्षित् सुधनुर्जह्नुर्निषधाश्वः कुरोः सुताः सुहोत्रो भूत् सुधनुषश्च वनोऽथ ततः कृति वसुस्तस्योपरिचरो बृहद्रथमुखास्ततः कुशाम्बमत्स्य प्रत्यग्र चेदिपाद्याश्च चेदिपाः बृहद्रथात् कुशाग्रोऽभूत् ऋषभस्तस्य तत्सुतः जज्ञे सत्यहितोपत्यं पुष्पवांस्ततत्सुतो जहुः अन्यस्यां चापि भार्यायां शकले द्वे बृहद्रथात् ते मात्रा बृहरुत्सृष्टे जरया चाभिसन्धिते
जीव जीवेति क्रीडन्त्या जरासन्धो भवत्सुतः। ततश्च सह देवोऽभूत् सोमापिर्यच्छ्रुतस्रवाः परीक्षित् धनपत्योऽभूत् सुरथो नाम जानवः। ततो विदुरथस्तस्मात् सार्वभौमस्ततोऽभवत्। जयसेनस्तत्तनयो राधिकोतो युतो ह्यभूत्। ततश्च क्रोधनस्तस्मात् देवातिथिरमुष्य च। ऋष्यतस्य दिलीपोऽभूत् प्रतीपस्तस्य चात्मजः। देवापि सन्तुनुस्तस्य बाल्लीक इति चात्मजाः। पितृराज्यं परित्यज्य देवापिस्तु वनं गतः। अभवञ्छन्तनु राजा प्राङ्महाभीषसंज्ञितः। यं यं कराभ्यां स्पृशति जीर्णं यौवनमेति सः। शान्तिमाप्नोति चैवाग्र्यां कर्मणा तेन सन्तनुः। समाद्वादस्तद्राज्ये नववर्ष यदा विभुः। सन्तनुर्ब्राह्मणैरुक्तः परिवेत्तायमग्रभुक्। राज्यं देह्यग्रजायासु पुरराष्ट्रविवृद्धये। एवमुक्तो द्विजैर्ज्येष्ठं छन्दयामास सुब्रवीत्। तन्मन्त्रिप्रहितैर्विप्रैर्वेदाद्विभ्रंशितो गिरा। वेदवादातिवादान् वै तदा वेदो ववर्षः। देवापिर्योगमास्थाय कलापग्राममाश्रितः। सोमवंशे कलौ नष्टे कृतादौ स्थापयिष्यति। बाल्लिका सोमदत्तोऽभूत् भूरिर्भूरिश्रवास्ततः। शलश्च शन्तनोरासीत् गङ्गायां भीष्म आत्मवान्। सर्वधर्मविदां श्रेष्ठो महाभागवतः कविः। वीरयूथाग्रणीर्येण रामोऽपि युधितोषितः। शन्तनोर्दाशकन्यायां जज्ञे चित्राङ्गदः सुतः। विचित्रवीर्यश्चावरजो नाम्ना चित्राङ्गदो हतः। यस्यां पाराशरात् साक्षात् वतीर्णो हरेः कला। वेदगुप्तो मुनिः कृष्णो यतोऽहमिदमध्यगाम्। हित्वा स्वशिष्यान् प्रह्लाद दीनभगवान् बादरायणः। मह्यं पुत्राय शान्ताय परं गुह्यमिदं जगौ। विचित्रवीर्योऽथोवाह काशीराजसुते बलात्। स्वयंवराधुपानीते अम्बिकाम्बालिके उभे। तयोरासक्तहृदयो गृहीतो यक्ष्मणामृतः। क्षेत्रे प्रजस्य वै भ्रातुर्मात्रोक्तो बादरायणः। धृष्टराष्ट्रं च पाण्डुं च विदुरं चाप्यजीजनत्। गान्धार्यां धृष्टराष्ट्रस्य जज्ञे पुत्रशतं नृप। तत्र दुर्योधनो ज्येष्ठो दुशलः चापि कन्यया। शापान्मेथुनरुद्धस्य पाण्डो कुन्त्यां महारथाः। जाता धर्मानिलेन्द्रेभ्यो युधिष्ठिरमुखास्त्रयः। नकुलः सहदेवश्च मद्र्याम्ना सत्यदस्रयोः। द्रौपद्यां पञ्चभ्यः पुत्रास्ते पितरो भवन्। युधिष्ठिरात् प्रतिविन्ध्यः श्रुतसेनो वृकोदरात्। अर्जुनाच्छ्रुतकीर्तिस्तु शतानीकस्तु नाकुलिः। सहदेवसुतो राजत् श्रुतकर्मा तथा परे। युधिष्ठिरात् तु पौरव्यां देवो कोऽथ घटोत्कचः। भीमसेनाद्धिडिम्बायां काल्यां सर्वगतस्ततः। सहदेवात् सुहोत्रं तु विजयासूतपार्वती। करेणुमत्यां नकुलो निरमित्रं तथार्जुनः। इरावन्तमुलूप्यां वै सुतायां बभ्रुवाहनं। मणिपूरपतेः सोऽपि तत्पुत्रः पुत्रिकासुतः। तव तातः सुभद्रायाम् अभिमन्युरजायत। सर्वातिरथजिद्वीर उत्तरायां ततो भवान्। परीक्षिणेषु कुरुषु द्रोणैर्ब्रह्मस्त्रतेजसा। त्वं च कृष्णानुभावेन सजीवो मोचितोऽन्तकात्। तवे मे तनयास्तात जनमे जयपूर्वकाः।
श्रुतसेनो भीमसेन उग्रसेनश्च वीर्यवान् जन्मेजयस्त्वां विदित्वा तक्षकान्निधनं गतं सर्पान् वै सर्पयागाग्नौ सहोष्यति रुषान्वितः कावसेयं पुरोधाय तुरं तुरगमेधयात् समन्तात् पृथिवीं सर्वां जित्वा यक्षति चाध्वरेः तस्य पुत्रः शतानीको याज्ञवल्क्यात्रयीं पठन् अस्त्रज्ञानं क्रियाज्ञानं शौनकात् परमेष्यति सहस्रानीकस्तत्पुत्रस्ततश्चैवाश्वमेधजः असीमकृष्णस्तस्यापि नेमिचक्रस्तु तत्सुतः गजाभये हृते नद्या कौशाम्ब्यां साधु वत्स्यति उक्तस्ततश्चित्ररथस्तस्मात् कविरथः सुतः तस्माच्च वृष्टिमास्तस्य सुषेणोऽथ महीपतेः सुनीथस्तस्य भविता निचक्षुर्यत्सुखी नलः परिप्लवः सुतस्तस्मान् मेधावी सुनयात्मजः निपञ्जयस्ततो दुर्वस्तिमिस्तस्मात् जनिष्यति तिमेर्बृहद्रथस्तस्मात् शतानीकः सुदासजः शतानीकात् दुर्दमनस्तस्यापत्यं बहीनरः दण्डपाणिर्निमिस्तस्य क्षेमेको भविता नृपः ब्रह्मक्षत्रस्य वै प्रोक्तो वंशो देवर्षि सत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्स्यति वै कलो अथ मागधराजानो भवितारो वदामि ते भविता सह देवस्य मार्जारिर्यच्छ्रुतश्रवाः ततो युतायुस्तस्यापि निर्मित्रोऽथ तत्सुतः सुनक्षत्रः सुनक्षत्रात् बृहत्सेनोऽथ कर्मजित् ततः श्रितञ्जयाद्विप्रः शुचिस्तस्य भविष्यति क्षेमोऽथ सुव्रतस्तस्मात् धर्मसूत्रः क्षमस्ततः द्युमत्सेनोऽथ सुमतिः सुबलो जनिता ततः सुनीता सत्यजिदथत् विश्वजिद्यत्रिपुञ्जयः बार्हद्रथाश्च भूपाला भाभ्यः साहस्रवत्सरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे 22 अथ 23 श्रीशुक उवाच अनोः सभा नरश्चक्षुः परोक्षश्च त्रयः सुताः सभा नरात् कालनरः सृजन्यस्तत्सुतस्ततः जन्मे जयस्तस्य पुत्र महाशीलो महामनाः उशीनरस्तितिक्षुश्च महामनस आत्मजो शिविर्वनः समिर्दक्षश्चत्वारोऽशीनरात्मजाः वृषादर्भासु वीरश्च मद्रः केकेय आत्मजाः शिवेश्चत्वार एवांसंस्तितिक्षोश्च रुषद्रथः ततो हेमोऽथ सुतपा बलिः सुतपसोऽभवत् अङ्गवङ्गकलिङ्गान्त्यः सुम्भपुण्ड्रान्ध्रसंज्ञिताः जग्गिरे दीर्घतमसो बलेः क्षेत्रे महीक्षितः चक्रुः स्वनाम्ना विषयान् षडिमान् प्राच्यकांश्च ते खनपानोऽङ्गतो जज्ञे तस्मात् दिविरथस्ततः सुतो धर्मरथो यस्य जज्ञे चित्ररथो प्रजाः रोमपाद इति ख्यातस्त तस्मै दशरथः सखा शान्तां स्वकन्यां प्रायच्छ दृश्यशृङ्गम् उवाहतां देवे वर्षति यं राम आनिन्युर्हरिणः सुतं नाट्यसङ्गीतवादित्रैर्विभ्रमालिङ्गनार्हणेः सतुराज्ञो नपत्यस्य निरुप्येष्टिं मरुत्वतः प्रजामदात् दशरथो येन लेभे प्रजाः चतुरङ्गो रोमपादात् पृथुलाक्षस्तु तत्सुतः बृहद्रथो बृहत्कर्मा बृहद्भानुश्च तत्सुताः आद्याद्बृहन्मनास्तस्मात् जयद्रथ उदार्थितः विजयस्तस्य सम्भूत्यां ततो धृतिरजायत ततो धृतव्रतस्तस्य
सत्कर्माधिरथस्ततः योऽसौ गङ्गातटे कीडन् मञ्जूषान्तर्गतं शिशुं कुन्त्यापविद्धं कानीनं न पत्यो करोत्सुतं वृषसेनः सुतस्तस्य कर्णस्य जगतीपतेः द्रुहोश्च तनयो बभ्रुः सेतुस्तस्यात्मजस्ततः आरब्धस्तस्य गन्धारस्तस्य धर्मस्ततो धृतः धृतस्य दुर्मनस्तस्मात् प्रचेतः प्राचेतसं शतं म्लेच्छाधिपतयो भूवन् नुदीचीं दिशमाश्रिताः तुर्वशोऽसश्च्युतो वह्निर्भर्गोऽथ भानुमान् त्रिभानुस्तत्सुतोऽस्यापि करन्धम उदारधिः मरुतस्तत्सुतो पुत्रः पुत्रं पौरवमन्वभूत् दुष्यन्तः च पुनर्भेजे स्वं वंशं राज्यकामुकः ययातेर्ज्येष्ठपुत्रस्य यदुर्वंशं नरर्षभ वर्णयामि महापुण्यं सर्वपापहरं नृणां यदुर्वंशनरः श्रुत्वा सर्वपापैः प्रमुच्यते यत्रावतीर्णो भगवान् परमात्मा नराकृतिः यदो सहस्रजित्प्रोष्टा नरो रिपुरिति श्रुताः चत्वारः सुनवस्तत्र शतजितप्रथमात्मजः महाहयो वेणुहयो हयश्चेति तत्सुताः धर्मस्तु हयशुतो नेत्रः कुन्तेः पिता ततः सोऽहञ्जिर्भवत्कुन्तेर्महिष्मान् भद्रसेनकः दुर्मदो भद्रसेनस्य धनकः कृतवीर्यशुः कृताग्निः कृतवर्मा च कृतौजाधनकात्मजाः अर्जुनः कृतवीर्यस्य सप्तद्वीपेश्वरोऽभवत् दत्तात्रेयाद्धरेरंशात् प्राप्तयोगमहागुणः न नूनं कार्तवीर्यस्य गतिं यास्यन्ति पार्थिवाः यज्ञदानतपोयोग श्रुतवीर्यजयाधिभिः 85,000 ह्यव्याहतबलः समाः अनष्टवित्तस्मरणो बुभुजेक्षयः षड्वशो तस्य पुत्रसहस्रेषु पञ्चेवोर्वरिता मृधे जयध्वजः सूरसेनो वृषभो मधुरुर्जितः जयध्वजात्तालजङ्घस्तस्य पुत्रशतं त्वभूत् क्षत्रं यत्तालजङ्घाख्य मौर्वतेजोपसंहृतं तेषां ज्येष्ठो वितिहोत्रो वृष्णिः पुत्रो मधुस्मृतः तस्य पुत्रशतं त्वाशीत् वृष्णिज्येष्ठं यतः कुलं माधवा वृष्णयो राजन् यादवाश्चेति संज्ञिताः यदुपुत्रस्य च कोष्ठः पुत्रो वृजिनवांस्ततः स्वाहिस्ततो ऋषे कुर्वै तस्य चित्ररथस्ततः शशविन्दुरमहायोगी महाभोजो महानभूत् 14 महारत्न चक्रवर्त्यपराजितः तस्य पत्नी सहस्राणां दशानां सुमहायशाः 10,00,000 पुत्राणां ताश्वजीजनत् तेषां तु षट्प्रधानानां पृथुस्रवस आत्मजः धर्मो नामोशनाथस्य हयमेधशतस्य याट् तत्सुतो रुचकस्तस्य 50 शृणु पुरुजिदृक्कमरुक्मेषु पृथुज्यामघसंगिताः ज्यामघस्त्वप्रजोऽप्यज्ञां भार्यां शैव्यापतिर्भयात् नाविन्दच्छत्रुभवनात् भोज्यां कन्या महारशीत् रथस्थां तां निरीक्षाः शैव्यापतिममर्षिता केयं कुहकमस्थानं रथमारोपितेति वै स्नुषा तवेत्यभीते स्मयन्ति पतिमब्रवीत् अहं वन्ध्या सपत्नी च स्नुषा मे युज्यते कथं जनयिष्यसि यं राज्ञे तस्येयमुपयुज्यते अन्वमोदन्त तद्विश्वे देवाः पितर एव च शैव्या गर्भमदात्काले कुमारं शुशुवे शुभं स विदर्भ इति प्रोक्त उपयेमे स्नुषां सतेम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां
संहितायां नवमस्कन्धे यदुवंशानुवर्णने त्रयोविंशोऽध्यायः। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच तस्यां विदर्भो जनयत् पुत्रो नाम्ना कुशक्रथो तृतीयं रोमपादं च विदर्भकुलनन्दनं रोमपादसुतो बभ्रो कृतिरजायत उशिकस्तत्सुतस्तस्मात् चेदिश्चेद्यादयो नृप क्रथस्य कुन्तिः पुत्रोऽभूत् धृष्टिस्तस्याथ निर्वृतिः ततो दशार्हो नाम्नाभूत् तस्य व्योमः सुतस्ततः जीमूतो विकृतिस्तस्य यस्य भीमरथः सुतः ततो नवरथः पुत्रो जातो दशरथस्ततः करम्भीशकुनेः पुत्रो देवरातस्तदात्मजः देवक्षत्रस्य तस्तस्य मधुः पुरुवशादनुः पुरुहोत्रस्त्वनुः पुत्रस्तस्यायुः सात्वतस्ततः भजमानो भजर्दिव्यो वृष्णिर्देवा वृधोन्दकः सात्वतस्य सुतः सप्त महाभोजश्च मारिष भजमानस्य निम्लोचिः किङ्किणो धृष्टिरेव च एकस्यामात्मजः पत्न्याम् अन्यस्यां च त्रयः सुताः शताजिच्च सहस्राजित् अयुताजिदिति प्रभो बभ्रुर्देवा वृधसुतस्तयोः श्लोको पठन्त्यमु यथैव शृणुमो दूरात् सम्पश्यामस्तथान्तिकात् बभ्रो श्रेष्ठो मनुष्याणां देवैर्देवा वृधः समः पुरुषः पञ्चषष्टिश्च सहस्राणि चाष्ट च ये मृतत्वमनुप्राप्ता बभ्रोर्देवा वृधादपि महाभोजोऽपि धर्मात्मा भोजा आस्तस्तदन्वये वृष्णेः सुमित्रः पुत्रोऽभूत् युधाजिच्च परन्तप सिनिस्तस्या न मित्रश्च निम्नो भूदनमित्रतः सत्राजितः प्रसेनश्च निम्नस्याप्यासतुः सुतौ अनुमित्रसुतो योऽन्यः सिनिस्तस्याथ सत्यकः युयुधानः सात्यकिर्वै जयस्तस्य कुणिस्ततः युगन्धरो न मित्रस्य वृष्णेः पुत्रो परस्ततः स्वफल्कश्चित्ररथश्च गान्धिन्यां च सफलकतः अक्रूरप्रमुख आसन् पुत्रा द्वादश विश्रुताः आसङ्गसारमेयश्च मृदुरो मृदुविद्गिरिः धर्मवृद्धः सुकर्मा च क्षेत्रोपेक्षोरिमर्दनः शत्रुघ्नो गन्धमादश्च प्रतिबाहुश्च द्वादश तेषां स्वसा सुचिराख्या द्वावक्रूरसुतावपे देववानुपदेवश्च तथा चित्ररथात्मजाः पृथुर्विदुरथादास्य बहवो वृष्णिनन्दनाः कुकुरो भजमानश्च शुचिः कम्बल्बर्हिषः कुकुरस्य सुतो वह्निर्विलोमातनयस्ततः कपोतरो मातस्यानुः सखायस्य च तुम्बुरुः अन्धको दुन्दुभिस्तस्मात् दरिद्योतः पुनर्वसुः तस्याहुकश्चाहुके च कन्या चैवाहुकात्मजौ देवकश्चोग्रसेनश्च चत्वारो देवकात्मजाः देववानुपदेवश्च सुदेवो देववर्धनः तेषां स्वसारः सप्त सन्धृतदेवादयो नृपा शान्तिदेवोपदेवा च श्रीदेवा देवरक्षिता सह देवा देवकी च वसुदेव उवाहताः कंशासुनामान्यग्रोधः कंकः शङ्कुः सुहुस्तथा राष्ट्रपालोऽथ सृष्टिश्च तुष्टिमानोग्रसेनयः कंसा कंसवती कंका शूरभूराष्ट्रपालिका उग्रसेन दुहितरो वसुदेवानुजस्त्रियः शूरो विदुरथादासीत् भजमानः सुतस्ततः शिनिस्तस्मात् स्वयं भोजो हृदयेकस्तत्सुतो मतः देवबाहु शतधनुः ऋतिवर्मेति तत्सुताः
देवमीढस्य सूरस्य मारिषा नाम पत्न्यभूत् तस्यां स जनयामास दशपुत्रान् कल्मषान् वसुदेवं देवभागं देवश्रवसमानकं सृञ्जयं श्यामकं कङ्कं शमीकं वत्सकं मृगं देवदुन्दुभयो देदुर्नकायस्य जन्मनि वसुदेवं हरे स्थानं वदन्त्यानकदुन्दुभिं पृथा च श्रुतदेवा च श्रुतकीर्तिः श्रुतश्रवाः राजाधिदेवी चेतैषां भगिन्यः पञ्चकन्यकाः कुन्तेः सख्युः पिता शूरो यपुत्रस्य पृथा मदात् शापदुर्वाससो विद्यां देवहूतिं प्रतोषितात् तस्या वीर्यपरीक्षार्थम् आजुहाव रविं शुचिं तदैवोपागतं देवं वीक्ष्य विस्मितमानसा प्रत्ययार्थं प्रयुक्ता मे याहि देव क्षमस्व मे अमोघं दर्शनं देवे आधत्से त्वयि चात्मजं यो निर्यथा न दुष्येत कर्ताहं ते सुमध्यमे इति तस्यां स आधाय गर्भं सूर्यो दिवं गतः सद्यः कुमारः संजज्ञे द्वितीय इव भास्करः संसात्य जन्नदीतो ये पृच्छालोकस्य बिभ्यति प्रपितामहस्तस्याम उवाह पाण्डुर्वै सत्यविक्रमः श्रुतदेवां तु कारुषो वृद्धशर्मा समग्रहीत् यस्यामभूद्दन्तवक्त्र ऋषिसप्तोदिते सुतः कैकेयो धृष्टकेतुश्च श्रुतकीर्तिमविन्दत सन्तर्दनादयस्तस्य पञ्चासनकैकया सुताः राजाधिदेव्यामावन्त्यो जयसेनो जनिष्ठः दमघोषश्चेदिराजः श्रुतश्रवसमग्रहीत् शिशुपालः सुतस्तस्याः कथितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतुबृहद्वलौ कंसवत्यां देवस्रवसः सुवीर इषुमस्तथा कङ्कयामानकाज्जातः सत्यजित्पुरुजित् तथा सृञ्जयो राष्ट्रपाल्यं च वृषदुर्मर्षणादिकान् हरिकेशहिरण्याक्षो शूरभूम्यां च श्यामकः मिश्रकेश्यामप्सर्षि वृकादीन् वत्सकस्तथा तक्षपुष्करशालादीन् दुर्वाक्ष्यं वृक आदधे सुमित्रार्जुनपालादि क्षमिकात्तो सुदामनि कङ्कश्च कर्णिकायां वै ऋतधामजया वपे पौरवीरोहणी भद्रा मदिरारोचना इला देवकी प्रमुखा आसन् पत्न्या आनकदुन्दुभे बलं गदं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तु रोहिण्यां पिता दीनूदपादयत् सुभद्रो भद्रवाहश्च दुर्मदो भद्र एव च पौरव्यास्तनया हेते भूताद्या द्वादशा भवन् नन्दोपनन्दकृतक सूराज्य मदिरात्मजाः कौसल्या केशिनं त्वेक मसूतकुलनन्दनं रोचनायामतो जाता हस्तहेमाङ्गदादयः इलाया मुरुवल्कादीन् युधमुख्या नजीजनत् विपृष्ठोधृतदेवायाम् एक आनकदुन्दुभे शान्तिदेवात्मजा राजत् क्षमप्रतिश्रुतादयः राजानः कल्पवर्षाद्या उपदेवाश्रुता दश वसुहंससुवंशाद्यः श्रीदेवायास्तु षट्सुताः देवरक्षितया लब्ध्वा नवचात्रगदादयः वसुदेवः सुता नष्टा वादधे सह देवया पुरविश्रुतमुख्यास्तु साक्षाद्धर्मो वसूनिव वसुदेवस्तु देवक्यम् अष्टपुत्रा नजीजनत् कीर्तिमन्तं सुषेणं च भद्रसेनमुदारधिः ऋजुं सम्मर्दनं भद्रं सङ्कर्षणमहीश्वरम् अष्टमश्रुतयोरासीत् स्वयमेव हरिः किल सुभद्रा च महाभागा तव राजन् पितामही यदा यदेहधर्मस्य क्षयो वृद्धिश्च चाप्मनः तदा तु भगवानीश आत्मानं सृजते हरिः न ह्यस्य जन्मनो हेतुः कर्मणो वा महीपते आत्ममायां विनेशस्य
परस्य द्रष्टुरात्मनः यन्माया चेष्टितं पुंसः स्थित्युत्पत्त्ययया हि अनुग्रहस्तन्निवृत्तेरात्मलाभाय चेष्यते अक्षौहिणीनां पतिभिर्रसुरैर्निपलाच्छनेः भुव आक्राम्यमानाय आभाराय कृतोद्यमः कर्माण्यपरिमेयाणि मनसापि सुरेश्वरैः सह सङ्कर्षणश्चक्रे भगवान् मधुसूदनः कलौ जनिष्यमाणानां दुःखशोकतमोनुदम् अनुग्रहाय भक्तानां सुपुण्यं व्यतनोद्यशः यस्मिन् सत्कर्षणपीयूषे यशस्तीर्थेब्बरे सकृत् श्रोत्राञ्जलिरुपस्पृश्य धुनुते कर्मवासनां भोजविष्ण्यन्धकमधु शूरसेन दशार्हके श्लाघनीये हितः शश्वत् कुरु सृञ्जय पाण्डुभिः स्निग्धस्मितैक्षितोदारैर्वाक्यैर्विक्रमलीलया नृलोकं रमयामास मूर्त्या सर्वाङ्गरम्यया यस्याननं मकरकुण्डलचारुकर्ण भ्राजत्कपोलसुभगं रविलासहासं नित्योत्सवं न तत्त्रिपुरदृशिभिः पिबन्त्यो नार्यो नराश्च मुदितः कुपिता निमेश्च जातो गतः पितृगृहाद्रजमेधितार्थो हत्वा रिपुंसुतशतानि कृतोरुदारः उत्पाद्यतेषु पुरुषः क्रतुभिः समीजे आत्मानमात्मनिगमं प्रथयञ्जनेषु पृथ्व्या स वै गुरुभरन् क्षपयन् कुरूणाम् अन्तः समुत्थकलिना युधि भूपचम्बः दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्योद्धवाय च परं समगात् स्वधाम इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां नवमस्कन्धे श्री सूर्यसोमवंशानुकीर्तने यदुवंशानुकीर्तनं नाम चतुर्विंशोऽध्यायः इति नवमः स्कन्धः समाप्तः। हरिः ओं तत्सत्। ॐ श्री परमात्मने नमः। श्रीमद्भागवतं दशमः स्कन्धः पूर्वार्धः। अथ प्रथमोऽध्यायः। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमाद्भुतं यदोश्च धर्मशीलस्य नितरां मुनिसत्तमा तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः अवतीर्य यदुर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वदविस्तरात् निवृत्ततर्षैरूपगीयमानात् भवोषधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात् पितामहा मे समरे मरञ्जयैर्देवव्रताद्या तीरथैस्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्मयत्प्लवाः दौर्ण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गत आत्तचक्रो मातुश्च मेय शरणं गताय
वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिः पुरुषकालरूपे प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वधस्य विद्वन्। रोहिण्यास्तनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना। कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वा संज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किमकरोन् मधुपुर्यां च केशवः भ्रातरं चावधीत् कंसं मातुरद्धा तदर्हणम्। देहं मानुषमाश्रित्य कतिवर्षाणि विष्णुभिः यदपुर्यां सह वात्सीत् पत्न्यः कत्यभवन् प्रभोः। एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्धधानाय विस्तृतम्। नैषाति दुःसहा क्षुन्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्बोज च्युतं हरिकथामृतम्। सूत उवाच एवं निशम्य भृगुनन्दन साधुवादम् वैयासकिः स भगवानथ विष्णुरातम् प्रत्यर्च्य कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवत प्रधानः। श्रीशुक उवाच सम्यक् व्यवसिता बुद्धिस्तव राजर्षि सत्तमा वासुदेव कथायां ते यज्जाता नैष्ठिकी रतिः। वासुदेव कथा प्रश्नः पुरुषान् स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतॄन् तत्पादः सलिलं यथा भूमिर्दृप्तनिपप्याज दैत्यानीकशतायुतेः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ गौर्भूत्वाशुमुखे खिन्ना क्रदन्ते करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत। ब्रह्मा तदुपधर्याथ सह देवैस्तया सह जगामासत्रिनयनस्तीरं क्षीरपयोनिधेः तत्र गत्वा जगन्नाथं देवदेवं वृषाकपें पुरुषं पुरुषसूक्तेन उपस्तस्थे समाहितः। गिरं समाधौ गगने समीरितां निशम्य वैधास्त्रिदशानुवाचः गां पौरुषीं मे शृणुतामरः पुनर्विधीयतामाशु तथैव माचिरम्। पुरेव पुंसा बधृतो धराज्वरो भवद्भिरञ्चर्यदुषूपजन्यताम् स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्या क्षपयश्चरेद्भुवि। वसुदेवगृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः। वासुदेवकलानन्तः सहस्रवदनः स्वराट् अग्रतो भविता देवो हरे प्रियचिकीर्षया विष्णोर्माया भगवते यया सम्मोहितं जगत् आदिष्टा प्रभुणांशेन कार्यार्थे सम्भविष्यते। श्रीशुक उवाच इत्यादिश्यामर्गणान् प्रजापतिपतिर्विभुः आश्वास्य च महिं गिरिभिः स्वधामा परमं ययो। शूरसेनो यदुपतिर्मथुरामावसन्पुरे माथुरान् शूरसेनाश्च विषयान् बुभुजे पुरा। राजधानी ततः साभूत् सर्वयादवभूभुजां
मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु कर्हिचिच्छारिर्वसुदेवः कृतोद्वहः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत् उग्रसेनसुतः कंसः स्वसुः प्रिय चिकीर्षया रश्मिन् हयानां जग्राह रौक्मैरथशतैर्वृतः 400 प्रारिबर्हं गजानं हेममालिनाम् अश्वानामयुतं सार्धं रथानां च 300 दासीनां सुकुमारीणां 200 समलङ्कृते दुहित्रे देवकः प्रादात् याने दुहित्रिवत्सलः शङ्खतुर्मृदङ्गाश्च नेदुर्दन्दुभयः समम् प्रयाणप्रक्रमे तावत् वरबद्धो सुमङ्गलम् पथि प्रगृहिणीं कंसम् आभाष्य हा शरीरवाक् अस्यास्त्वामष्टमो गर्भ हन्तायां वहसे बुध इत्युक्तः सकलः पाप भोजानां कुलपाञ्चनः भगिनीं हन्तुमारब्धः खङ्गपाणिः कचिग्रहेत् तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच श्लाघनीय गुणः सूरेर्भवान् भोजयशस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्वाह पर्वणि मृत्युर्जन्मवतां वीर देहे न सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देहि कर्मानुगो वशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः व्रजन्स्तिष्ठन् पदैकेन यथैवैकेन गच्छते यथा तृणजलूकैवं देहि कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेन भिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृतिः यतो यतो धावति दैवचोदितं मनोविकारात्मकमापपञ्चषु गुणेषु माया रचितेषु दैह्यसौ प्रपद्यमानः सह तेन जायते ज्योतिर्यथैव डकपार्थिवेश्वदः समीरवेगानुगतं विभाव्यते एवं स्वमाया रचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचिद्रोहम् आचरेत् स तथाविधः आत्मनः क्षेममन्विच्छन् द्रोग्धुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीम् इमां त्वं दीनवत्सलः श्रीशुक उवाच एवं स सामभिर्भेदैर्बोध्यमानोऽपि दारुणः न न्यवर्तत कौरव्य पुरुषादाननुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तं कालं प्रतिव्योढुम् इदं तत्रान्वपद्यत मृत्युर्बुद्धिमतापोह्य यावद्बुद्धिबलोदयम् यद्यसो न निवर्तते नापराधोऽस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमाम् सुता मे यदि जायेरन् मृत्युर्वा न म्रियेत चेत् विपर्ययो वां किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तते निवृत्तः पुनरापतेत्
अग्निर्यथा दारुवियोगयोगयोर्रदृष्टतोऽन्यत्र निमित्तमस्ति एवं हि जन्तरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमृश्यतं पापं यावदात्मनिदर्शनं पूजयामास वैशौरिर्बहुमानपुरःसरं प्रसन्नवदनाम्भोजो निशंशं निरपत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत्। वसुदेव उवाच न ह्यस्यास्ते भयं सौम्य यद्वागाः शरीरिणि पुत्रान् समर्पयिष्येस्या यतस्ते भयमुत्थितम्। श्रीशुक उवाच स्वसुरवधानिवृत्ते कंस तद्वाक्यसारिवत् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम्। अथ काल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुसुवे चाष्टौ कन्यां चैवानुवत्सरम्। कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण सोन्निताद्यतिविह्वलः। किं दुस्सहं नु साधूनां विदुषां किमपेक्षितम् किं कार्यं कदर्याणां दुस्त्यजं किं धृतात्मनां। दृष्ट्वा समत्वं तच्छोरः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत्। प्रतियातु कुमारोऽयं न ह्यस्मादस्ति मे भयम् अष्टमाद्युवयोर्गर्भान् मृत्युर्मे विहितः किल। तथेति सुतमादाय यया वानकदुन्दुभिः नाभ्यनन्दत तद्वाक्यम् असतो विजितात्मनः। नन्दाद्याये व्रजे गोपा याश्चामीशां च योषितः वृष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः सर्वै वै देवता प्राया उभयोरपि भारत यातयो बन्धुसुहृदो ये च कंसमनुव्रताः। एतत् कंसाय भगवान् संशाभ्येत्य नारदः भूमिर्भाराय मालानां दैत्यानां च वधोद्यमम्। ऋषिर्विनिर्गमे कंसो यदुन्मत्वासुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति देवकीं वसुदेवं च निगृह्य निगडेर्गृहे जातमहन्पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा नन्ते ह्यः सुत्रिपो लुब्धा राजानः प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं काले नेमिं यदुभिः स व्यरुध्यत उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारोपक्रमे प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच प्रलम्ब बकचाणूर तृणावर्तमहाशनेः मुष्टिकारिष्टिद विविध
पूतनाकैषिधेनुकेः अन्यश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलिमागधसंश्रयः ते पीडितानि विविशुः कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कौसलानपि एके तमनुरुन्धाना यातयः पर्युपासते हतेषु षट्सु बालेषु देवक्या अग्रसेनिना सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमायां समादिशत् गच्छ देवि व्रजं भद्रे गोपगोभिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्यश्च कंससंविघ्ना विवरेषु वसन्तिः देवक्या जठरे गर्भं शैशाख्यं धाम मामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशय अथाहमंशभागेन देवक्यः पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि अर्चिष्यन्ति मनुष्यास्त्वां सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदां नामधेयानि कुर्वन्ते स्थानानि च नरा भुवि दुर्गेति भद्रकालेति विजया वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणीशानि शारदेत्यम्बिकेति च गर्भसङ्कर्षणात्तं वै प्राहुः सङ्कर्षणं भुवि रामेति लोकमरणात् बलं बलवदुच्छयात् सन्दिष्ट्वैवं भगवता तथेत्योमिति दत्वचः प्रतिगृह्य परिक्रम्य गामगता तत्तथा करोत् गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया अहो विश्रंसितो गर्भ इति पौरा विचक्रुषुः भगवानपि विश्वात्मा भक्तानामभयङ्करः आविवेशां सभागेन मन आनकदुन्दुभे स बिभ्रत्पौरुषं धाम भ्राजमानो यथा रविः दुरासदोति दुर्धर्षो भूतानां सम्बभूवः ततो जगन्मङ्गलमच्युताशं समाहितं शूरसुतेन देवी ददार सर्वात्मकमात्मभूतं काष्ठावयथानन्दकरं मनस्तः सा देवकी सर्वजगन्निवास निवासभूता नितरां नरेजे भोजेन्द्रगेहेऽग्निशिखे वरुद्धा सरस्वती ज्ञानखले यथा सती तां वीक्ष्य कंसः प्रभयाजितान्तरां विरोचयन्तीं भवनं शुचिस्मिताम् आहैष मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्नपुरेयमिदृशि किमद्य तस्मिन् करणीयमासु मे यदर्थतन्त्रो न विहन्ति विक्रमं स्त्रियः स्वसुर्गुर्मत्यावधोऽयं यशः श्रियं हन्त्यनुकालमायुः स एष जीवन् खलु सम्परेतो वर्तेत योऽन्त्यन्तनिशंसितेन देहे मृते तं मनुजा शपन्ते गन्तातमोन्धं तनुमानिनो ध्रुवम्
इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आस्ते प्रतीक्षस्तज्जन्म हरेर्वेरानुबन्धकृत् आसीनः संविशंस्ततिष्ठन् भुञ्जानः पर्यटन्महीं चिन्तयानो ऋषिकेशम् अपश्यत तन्मयं जगत् ब्रह्मा भवश्च तैत्रत्य मुनिभिर्नारदादिभिः देवः सानुचरैः साकं गिरिभिर्वृषमणेडयन् सत्यं व्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकायनौषौ द्विफलस्त्रिमूलश्चतुरशः पञ्चविधः षडात्मा सप्तत्वगष्टविटपो नगाक्षो दशच्छदि द्विखगुह्यद्विवृक्षः त्वमेव एवास्य सतः प्रसूतिस्त्वं सन्निधानं त्वमनुग्रहश्च त्वन्मायया संवृत्तचेतस्त्वां पश्यन्ति नाना न विपश्चितो ये बिभर्षिरूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्त्वोपपन्नानि सुखावहानि सताम भद्राणि मोहखलानां त्वय्यम्बुजाक्षाखिलसत्त्वधाम्नि समाधिना वैशितचेतशैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धिम् स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवाणवं भीममदभ्रसौहृदा भवत्पदाम्भोरुहनावमत्र ते निधाय याता सदनुग्रहो भवान् येन्यैरविन्दाक्षविमुक्तमानिनस्त्वय्यस्तभावादविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यधो नादृतयुष्मदङ्घ्रयः तथा न ते माधव तावकाः क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वय्याभिगुप्ता विचरन्ति निर्भया विनायकानीकपमूर्धसु प्रभो सत्त्वं विशुद्धं श्रयते भवान् स्थितो शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोगतपसमाधिभिस्तवार्हणं ये न जनसमीहते सत्त्वं न ते धातरिदं निजं भवेत् विज्ञानमज्ञानभिदापमार्जनं गुणप्रकाशेऽनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्मकर्मभिर्निरूपितव्ये तव तस्य साक्षिणः मानोवचोभ्यामनुमेयवर्त्मनो देवक्रियाया प्रतियन्यथापि हि शृण्वन् गुणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते कृशासु यस्त्वच्चरणारविन्दयोराविष्टचेता न भवाय कल्पते दिष्ट्या हरेष्या भवतः पदो भुवो भारापनीतस्तव जन्मनेशितो दिष्ट्याङ्कितां तत्पदकेषु शोभनैर्दक्ष्यामगां द्यां च तवानुकम्पिताम् न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोध स्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मनि मत्स्यास्वकच्छपनिसिंहवराहहंस राजन्यविप्रविबुधेषु कृतावतारः त्वं पासि नस्त्रिभुवनं च यथाधुनेश भारं भुवो हरयदुत्तमवन्दनं ते
दिष्ट्याम्बते कुक्षिगतः परं पुमान् नंशेन साक्षात् भगवान् भवायनः मा भूद्भयं भोजपतेर्मुमूर्षो गोप्ता यदूनां भविता तवात्मजः। श्रीशुक उवाच इत्यभिष्टूय पुरुषं यद्रूपमनिदं यथा ब्रह्मेशानपुरोधाय देवा प्रतिययुर्दिवम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे गर्भगतविष्णोर्ब्रह्मादिकृतस्तुतिर्नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच अथ सर्वगुणोपेतः कालः परमशोभनः यर्ह्येवाजनजन्मर्क्षं शान्तर्क्षग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोडो गणोदयं महीमङ्गलभूयिष्ठ पुरग्रामव्रजाकरा नद्यः प्रसन्नसलिला हृदा जलरुहश्रियः द्विजालीकुलसन्नादस्तबकावनराजयः ववो वायोः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धत मनाश्यासनप्रसन्नानि साधूनामसुरद्रुहां जायमाने जने तस्मिन् नेन्दुरदुन्दुभयो दिवि जगुः किन्नरगन्धर्वास्तुष्टुवो सिद्धचारणाः विद्याधर्यश्च नृतुर्सरोभिः समं ददा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विता मन्दं मन्दं जलधरा जगर्जुर्नुसागरम् निशीथे तम उद्भूते जायमाने जनार्दने देवक्यां देवरुक्पुण्यां विष्णु सर्वगुहाशयः आविरासीद्यथा प्राच्यं दिशीन्दुर्रिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदशौभगं महार्हवैदुर्यकिरीटकुण्डला विशापरेष्वक्तसहस्रकुन्तलम् उद्यामकाञ्चङ्गदकङ्कणादिभिर्विरोचमानं वसुदेव ऐक्षत स विस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारो सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ दवधार्य पूरुषं परं नताङ्गः कृतधिकृताञ्जलिः स्वरोचिषा भारतसूतिकागृहं विरोचयन्तं गतिभिः प्रभाववेत्। वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृते परे केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृतेद्यं सृष्ट्वाग्रे त्रिगुणात्मकं तदनु त्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे येथे मे विकृता भावात् तथा ते विकृतिः सह नानावीर्या पृथग्भूता विराजं जनयन्ति सन्निपत्य समुत्पाद्य दृश्यन्ते नुगुता इव प्रागेव विद्यमानत्वान् न तेषामिह सम्भवः
एवं भवान् बुद्ध्यनुमेयलक्षणे ग्राह्यैर्गुणे सन्नपि तद्गुणाग्रह अनावृतत्वाद् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यक् यतस्त्यक्तमुपाददत् पुमान् त्वत्तोऽस्य जन्मस्थितिसंयमान् विभो वदन्त्यनीहाद्गुणाद् विक्रियात् त्वईश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः स त्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरीक्षिषुर्गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूथपैर्निव्यूहमाना निहनिष्यसे च मुः अयं त्वसभ्यस्तव जन्मनो गृहे श्रुत्वाग्रजास्तेऽन्यवधीतसुरेश्वरः स तेऽवतारं पुरुषे समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः श्रीशुक उवाच अथैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुबाधावत् कंसात् भीता शुचिस्मिता देवक्युवाच रूपं यत्तत्प्राहुरव्यक्तम् आद्यं ब्रह्म ज्योतिर्निर्गुणं निर्विकारं सत्ता मात्रं निर्विशेषं निरीहं स त्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वदितं भूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयास्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः प्रयायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत् त्वत्पादाब्जं प्राप्य दृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपेति स त्वं घोरादुग्रसेनात्मजानन् नस्त्राहित्रास्तान्धृत्य वित्रासहासे रूपं चेदं पौरुषं ध्यानधिष्ण्यं मां प्रत्यक्षं मांसदृशां कृचिष्टाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवद्धेतुः कंसादहमधीरधिः उपसंहर विश्वात्मन् नदो रूपमलौकिकम् शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत् स्वतनो निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भूदहो निलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भुः कृष्णे स्वायम्भुवेशते तदायं सुतपा नाम प्रजापतिरकल्मषः युवाम्बे ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः सन्नियम्येन्द्रियग्रामं ते पाथे परमं तपः वर्षवातातपहिमघर्म कालगुणान्ननु सहमानो स्वासरोधवनिर्धूत तनोमलो क्षीर्णपर्णानिलाहार
उपशान्तेन चेतसा मत्तः कामान् भिप्सन्त मदाराधनमीहतुः एवं वा तप्यतो तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि 12 तदा वां परितुष्टोऽहं ममुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुराशं वरदराट् युवयोः कामदित्सया ध्रियतां वर इत्युक्ते मादृशो वामृतः सुतः अजुष्टाग्राम्य विषया वनपत्यो च दम्पते न वव्राथेपवर्गं मे मोहितो मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् भुञ्जाथां युवां प्राप्तमनोरथो अदृष्टान्यतमं लोके शीलोर्दार्यगुणे स्वमम् अहं सुतो वामभवं वृष्णिर्गर्भ इति श्रुतः तयोर्वां पुनरेवाहम् आदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाथवां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सते एतद्वा दर्शितं रूपं रागजन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते युवां मा पुत्रभावेन ब्रह्मभावेन चासकृत् चिन्तयन्तो कृतस्नेहो यासेथे मद्गतिं पराम् श्रीशुक उवाच इत्युक्त्वा सिद्धरिस्तूष्णीं भगवानात्ममायया पित्रो सम्पश्यतो सद्य बभूव प्राकृतः शिशुः ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादाय ससूतिकागृहात् यदा बहिर्गन्तुमिये सतर्ह्यजा या योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्तेषु पौर्वेष्वपि शायितेष्वथ द्वारस्तु सर्वा विहिता दुरत्यया बृहत्कपाटाय सकिल्लसङ्खले ता कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवेः ववर्षपर्जन्य उपांशुगर्जित शेषोन्वगाद्वारिनिवारयन् फणेः मघो निवर्षत्य सकृत्य मानुजा गम्भीरतो योगजवोर्मिफेनिला भयानका भर्तशताकुला नदी मार्गं ददौ सिन्धुरिव श्रियः पतेः नन्दव्रजं विरुपेत्य तत्र तान् गोपान् प्रसुप्तान्नुपलभ्य दिद्रया सुतं यशोदाशयने निधाय तत्सुतामुपादाय पुनर्गृहानगात् देवक्याशयनेन्यस्य वसुदेवोऽथ दारिकां प्रतिमुच्य प्रदोर्लोहम् आस्ते पूर्ववदावृतः यशोदानन्दपत्नी च जातं परमबुध्यत नातलिङ्गं परिश्रान्त निद्रयापगतस्मृतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयो अध्यायः। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच बहिरन्तः पुरद्वारः सर्वः पूर्ववदावृताः ततो बालध्वनिं श्रुत्वा गृहपालः समुत्थिताः ते तु तूर्णमुपव्रज्य देवक्या गर्वजन्मतत् आचाख्युर्भोजराजाय यदुद्विग्नः प्रतीक्षते स तल्पाच्चूर्णमुत्थाय कालोऽयमिति विह्वलः सूते गृहमगात्तूर्णं प्रस्खलन्मुक्तमूर्धजः तमाह भ्रातरं देवी कृपणाकरुणं सते स्नुषेयं तव कल्याणस्त्रियं माहन्तुमर्हसि बहवो हिंसिता भ्रातः शिशवः पावकोपमाः
त्वया देव निशिष्टेन पुत्रिकैका प्रदीयताम् नन्वहं ते यवा राजा दीना हतुसुता प्रभो दातरमर्हसि मन्दाय अङ्गे मां चरमां प्रजाम् श्रीशुक उवाच उपगुह्यात्मजामेवं रुदत्यादीनदीनवत् याचितस्तां विनिर्भर्त्स्य हस्तादाचिच्छिदे खलः तां गृहीत्वा चरणयोर्जातमात्रां स्वसुसुताम् अपोथ यच्छिला पृष्ठे स्वार्थो न मुलितः सौहृदः सा तद्धस्ता समुत्पत्य सद्यो देव्यम्बरं गता अदृश्यतानुजा विष्णु सायुधाष्टमहाभुजा दिव्यस्त्रगम्बरालेपर रत्नाभरणभूषिता धनुशूलेषु चरमाशे शङ्खचक्रगदाधरा शुद्धचाराणगन्धर्वैरप्सरः किन्नरो रगेः उपाहृतोरुबलिभिः स्तूयमानेदमब्रवीत् किं मया हतया मन्दा जातः खलु तवान्तकृत् यत्र को वा पूर्वशत्रुर्माहिंसे कृपणान् वृथा इति प्रभाष्यतं देवी मायां भगवती भुवि बहुनामनिकेतेषु बहुमाना बभूवः तया भीतमाकर्ण्य कंसः परमविस्मितः देवकीं वसुदेवं च विमुच्य प्रसृतो ब्रवीत् अहो भगिन्यहो भामा मया वाम्बत पाप्मना पुरुषात् इवापत्यं बहवो हिंसिताः सुताः स त्वहं त्यक्तज्ञातिसुहृत्खलः कालान् लोकान् व्यगमिष्यामि ब्रह्महेवमृतस्वसन् दैवमप्यनृतं वक्ति न मत्या एव केवलं यद्विश्रम्भादहं पाप स्वसुर्निहतवाञ्छिषून् मां शोचतं महाभागा वात्मजान् स्वकृतं भुजः जन्तवो न सदैकत्र देवाधीनास्तदा सते भुवि भौमानि भूतानि यथा यान्त्यपयान्ति च नायमात्मा तथैतेषु विपर्येति यथैव भू यथा नेवं विदो वेदो यत् आत्मविपर्ययः देहयोगवियोगौ च संसृतिर्न निवर्तते तस्मात् भद्रे स्वतनयान् मया व्यापदिदानपि मानसो च यतः सर्वः स्वकृतं विन्दते वशः या बद्धतोऽस्मि हन्तास्मि यामात्मानं मन्यते स्वदृक् तावदत्तभिमानज्ञो बाध्यबाधकतामियात् क्षमध्वं मम दौरात्म्यं साधवो दीनवत्सलाः इत्युक्त्वा श्रोमुखपादो शालस्वस्त्रो रथाग्रहीत् मोचयामास निगडात् विश्रब्धकन्यका गिरा देवकीं वसुदेवं च दर्शयन्यात्मसौहृदम् भ्रातुः समनुतप्तस्य क्षान्त्वा रोषं च देवकी व्यसृज्यद्वसुदेवश्च प्रहस्य तमुवाचः एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रभवाहन्धे स्वपरेति विधायतः शोकहर्षभयद्वेष लोभमोहमदान्विताः मिथोघ्नन्तं न पश्यन्ते भावैरभावं पृथग्दृशः श्रीशुक उवाच कंस एवं प्रसन्नाभ्यां विशुद्धं प्रतिभाषितः देवकी वसुदेवाभ्याम् अनुज्ञातो विशद्गृहं तस्यां रात्यां व्यतीतायां कंस आहूय मन्त्रिणः तेभ्य आचष्ट तत्सर्वं यदुक्तं योगनिद्रया आकर्ण्य भर्तुर्गदितं तमोचुर्देवशत्रवः देवान् प्रतिकृतामर्षा दैतययानातिकोविदाः एवं चेत्तर्हि भोजेन्द्र पुरगामप्रजादिषु अनिर्दशान्निदर्शाश्च हनिष्यामोऽद्य वै शिशून् किमुद्यमैः करिष्यन्ते देवः समरभीरवः नित्यमुद्वग्निमनसो जाघोषैर्धनुषस्तव अस्य तस्ते शरव्रातैर्हन्यमानः समन्ततः जिजीविषव उत्सृज्य पलायन्न पराययुः केचित् प्राञ्जलयो दीना न्यस्तशस्त्रादिवौकसः मुक्तकच्छशिखा केचित् भीता स्म इति वादिनः न त्वं विस्मृतशस्त्रास्त्रान् विरथान् भयसंवृतान् हंसन्यासक्तविमुखान् भग्नचापान् न युध्यतः किं क्षेमाशूरैर्विबुधैर् संयुगविकत्थनैः प्रहोजुषा किं हरिणा
शम्भुना वा वनौकसा किमिन्द्रेणाल्पवीर्येण ब्रह्मणा वा तपस्यता तथापि देवः सा पत्न्या नोपेक्षा इति मन्महे ततस्तन्मूलखनने नियुक्ष्वास्माननुव्रतान् यथा मयोऽङ्गे समुपेक्षितोऽन्निभिर्शक्यते रूढपतश्चिकित्सितुम् यथेन्द्रियग्राम उपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते मूलं हि विष्णुदेवानां यत्र धर्मः सनातनः तस्य च ब्रह्मगो विप्रास् तपो यज्ञाय दक्षिणाः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलाना गाश्च हन्मो हविर्दुघाः विप्रा गावश्च वेदाश्च तपः सत्यं दमः शमः श्रद्धा दया तितिक्षा च क्रतवश्च हरेस्तनुः स हि सर्वसुराध्यक्षो ह्यसुरद्विडगुहाशयः तन्मूला देवतः सर्वाः सेश्वरः स चतुर्मुखाः अयं वै तद्वधोपायो यदृषीणां विहिंसनम् श्रीशुक उवाच एवं दुर्मन्त्रिभिः कंशः सहसं मन्त्रदुर्मतिः ब्रह्महिंसां हितं मेने कालपाशावृतोऽसुरः सन्दिश्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षो दानवान् गृहमाविशत् ते वैरजः प्रकीर्तयस्तमसा मूढचेतसः सतां विद्वेषमाचेरु राराधगतमित्यवः आयुः श्रियं यशोधर्मं लोकानाशिष एव च हन्ति श्रेयांसि सर्वाणि पुंसो महदतिक्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्थोऽध्यायः। अथ पञ्चमोऽध्यायः। श्रीशुक उवाच नन्दस्त्वात्मज उत्पन्ने जातह्लादो महामनाः आहूय विप्रान् वेद स्नातः शुचिरलङ्कृतः वाचयित्वा स्वस्त्ययनं जातकर्मात्मजस्य वै कारयामास विधिवत् पितृदेवार्चनं तथा धेनूनां नियुते प्रादात् विप्रेभ्यः समलङ्कृते तिलाद्रीन् सप्तरत्नौघ शातकौम्भाबराभृतान् कालेन स्नानशौचाभ्यां संस्कारैस्तत्सेज्यया